व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः सर्वे जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। ह्यस्तने अष्टम्याः अवकाशः आसीत्। पूर्वदिने तत्र तावत् कथं तत्र आदैः समुदायस्य वृद्धिसंज्ञा न भवति, प्रत्येकं भवति इति विषये विचारः अभवत्। अद्य विचार्यते आदैच् इत्यत्र तपरकरणं किमर्थं वर्तते। भाष्यकारस्तथा जिज्ञासामपि उत्थापयति। अथ किमर्थम् आकारः तपरः क्रियते। आकारस्य तपर विषये चर्चा अस्ति। एतस्य तात्पर्यम् आगच्छति यत् प्रश्नः आञ्जः वर्तते किम् आदाय वर्तते। यतोहि वर्णानां विषये तत्र पक्षद्वयम्, जातिपक्षः व्यक्तिपक्षः। जातिपक्षे तत्र ह्रस्वाः दीर्घाः प्लुताः सर्वेपि आकाराः तत्र उपस्थिताः भविष्यन्ति। तेषु तत्र केवलं दीर्घस्यैव ग्रहणं भवेत्, अन्येषां न भवेत्। एतदर्थम् अयं प्रश्नः वर्तते, अर्थात् दीर्घाकार भिन्नानां निवृत्त्यर्थम् इति वक्तुं शक्यते। व्यक्तिपक्षे यद्यपि यस्योच्चारणं तस्यैव ग्रहणं भवति इति सामान्यः नियमः, तथापि एकः पक्षः वर्तते गुणाः अभेदकाः इति रीत्या गुणान्तरयुक्ताः ये वर्ण तत्र आकाराः सन्ति तेषामपि ग्रहणं भवितुमर्हेत्। भवतु नाम ह्रस्वस्य ग्रहणं न स्यात्, दीर्घस्य ग्रहणं न स्यात्, दीर्घस्यैव केवलं ग्रहणं स्यात्, प्लुतस्य ग्रहणं न भवेत्। किन्तु ये अनुनासिकाः, उदात्ताः, अनुदात्ताः, स्वरिताः तेषां ग्रहणस्य प्रसङ्गः स्यात्। एतदर्थं तेषां ग्रहणं भवति न वा इति सर्वं मनसि निधाय अथ किमर्थम् आकारः तपरः क्रियते प्रश्नः भवति। एतस्य उत्तरं ददाति कात्यायनः। आकारस्य तपरकरणं सवर्णार्थम्। आकारस्य यत् तपरकरणं वर्तते तत् सवर्णानां ग्रहणार्थम्। एतस्य व्याख्यानं भगवान् भाष्यकारः विदधाति। आकारस्य तपरकरणं क्रियते किं प्रयोजनं सवर्णार्थं तपरतस्काले चित्कालानां सवर्णानां ग्रहणयुक्ता स्यात् केषाम् उदात्तानुदात्तस्वरितानाम्। आकारस्य तपरकरणं क्रियते। किमर्थं तपरकरणं सवर्णानां ग्रहणार्थं। सवर्णग्राहकं सूत्रं किमस्ति। यतोहि अत्र अणुदिसवर्णस्यात् प्रत्येकसूत्रस्य सूत्रेण तत्र सवर्णानां ग्रहणं न प्राप्नुयात्। किमर्थं तत्र दीर्घः आकारः वर्णसमाने न पठितः, अणत्वेन तस्य ग्रहणमपि न भवितुमर्हति। एतस्मिन् विषये तत्र तुल्यास्प्रत्यं सवर्ण इति सूत्रविषये, नाज्यलो इति सूत्रविषये तत्र वाक्यापरिसमाप्ति न्यायः तत्र दत्तः वर्तते। कथं न भवति तत्र ग्रहणं।
तत्र सम्यक्तया प्रतिपादनं भविष्यति। तत्र एवं वर्तते हलन्त्यम् उपदेशे जन्मास्तिकित् तपस्तत्कालस्य नारायणे तो हलन्त्यम् आदिरन्तेन सहेता तुल्यास्य प्रथमं सवर्णं नाजलौ अणुतिसवर्णश्चाप्रत्याः एतानि पंचसूत्राणि सन्ति। अत्र केवलं वर्णसमाम्नाये ये पठिताः वर्णाः यद् रूपेण पठिताः तेषामेव केवलं ग्रहणं भवति, अन्येषां तत्र ग्रहणं न भवति इति तत्र प्रतिपादितं वर्तते। अतः अणुदिसवर्णश्चाप्रत्ययः इत्यनेन दीर्घस्य अकारस्य अग्रहणात् अत्र सवर्णानां ग्रहणत्वापत्तिः न भवितुमर्हति इति कृत्वा अत्र तपस्तत्कालस्य इति सूत्रमत्र प्रोक्तं वर्तते। तत्कालानां सवर्णानां ग्रहणं स्यात्। तर्हि कथं ग्रहणं स्यात्? यतोहि तपस्तत्कालस्य यः तपः शब्दः तत्र समासद्वयं तात्परः तपरः इति एकः पक्षः, तः परः यस्मात् असौ तपरः इति द्वितीयः पक्षः। तो अत्र तः परः यस्मात् इति विग्रहे अर्थात बहुव्रीहि समास विधाने अत्र यः तकारः सः तकारः आकारात् परः वर्तते। तो उच्चार्यमाण यः आकारः स उच्चार्यमाण समकालस्यैव संज्ञा स्यात्। उच्चार्यमाण समकालानाम् अर्थात तत्र द्विमात्रिकानाम् तत्सवर्ण उदात्तानुदात्त स्वरितानाम् एतेषां ग्रहणं स्यात्। अतएव अत्र केषाम् इति विषये उदात्तानुदात्त स्वरितानां ग्रहणं भवति एवं रूपेण तत्र कथनं जायते। अत्रापि तत्र विचारः यः वर्तते आकारस्य तपर्करणं क्रियते। अत्रापि कश्चन विचारः भवति। यत् आकारस्य तपर्करणं यः भवति कस्मिन् पक्षे भवति? जाति पक्षे भवति, व्यक्ति पक्षे भवति। यद्यपि एतस्य विचारः सञ्जातः जाति पक्षेपि तत्र सर्वेषां ग्रहणम् आपतति, व्यक्ति पक्षेपि तत्र गुणान्तराणां तत्र ग्रहणार्थं तस्य व्यवस्था भवितुमर्हति। अतएव अत्र विचारः भवति यत् व्यक्तिः पदार्थः भेदकाः गुणाः इति तत्र व्यक्तिः पदार्थः गुणः भेदकाः इति पक्षे यदा तत्र व्यक्ति विषये उच्चारणं भवति, पदार्थं मत्वा उच्चारणं भवति, गुणाः भेदकाः इति पक्षे यदा उच्चारणं भवति तदा यत् गुणविशिष्टस्य उच्चारणं भवति तद् गुणविशिष्टस्यैव ग्रहणं भवति, तस्यैव तत्र संज्ञा जायते, वृद्धिसंज्ञा भविष्यति। किन्तु तेन आकारेण तत्र उदात्तानुदात्त स्वरितानाम् अनुनासिकानां ग्रहणं स्यात् इति कृत्वा तदर्थम् एतत् तपरकरणं क्रियते इति विचारः भवति। अत्र जायते किंच कारणं न स्यात्। तपर्करणं न क्रियते चेत् तर्हि उदात्तानुदात्त स्वरितानां ग्रहणं कथं न स्यात्? यतो हि एवं दृश्यते गुणाः अभेदकाः भवन्ति। कश्चन एवं भूतः जनः यः मुण्डितः, यस्मिन् समये मुण्डितः तस्वरूप विशिष्टा एव क्वचित् चौरकर्म कृतवान्। अनन्तरं तस्य शोभनाः केशाः सञ्जाताः, कुन्तलाः केशाः अभवन्। केनापि सह
मुंडितः यदा आसीत् तस्मिन् समये दृष्टः आसीत्, अधुना कुन्तलकेशः भवति, तदापि सः ज्ञायते अयमेव यः चौर्यं कृतवान् एवं रूपेण। गुणानाम् अभेदकत्वादेव एतादृशं ज्ञानं जायते। अतः गुणः अभेदकः इति पक्षे तत्र तादृशः विचारः भवति। अतः स्वयमेव उदात्तानुदात्तस्वरितानां ग्रहणं स्यात्, अत्र तपःकरणस्य आवश्यकता नास्ति इति सर्वं मनसि निधाय किञ्च कारणं न स्यात् इति प्रश्नः भवति। भाष्यकारः वार्तिककारः एतस्मिन् विषये कथयति भेदकत्वात् स्वरस्य। स्वराः अपि भेदकाः भवन्ति, भेदकाः उदात्तादयः। व्यक्तिपक्षे गुणाः अभेदकाः न सन्ति, भेदकाः सन्ति इति मत्वा तत्र विचारः कथं पुनर्ज्ञायते भेदकाः उदात्तादयः। एवं विदृश्यते लोके य उदात्ते कर्तव्ये अनुदात्तं करोति खंडिकोपाध्यायः तस्मै चपेटां ददाति अन्यत्वं करोषीति इति गुरुकुले अध्ययन समये यदा वेदाध्ययनं भवति तस्मिन् समये यः कश्चन अध्येता वेदाध्येता छात्रः उदात्ते कर्तव्ये अनुदात्तं करोति तर्हि तस्मै उपाध्यायः चपेटां ददाति। अत्र खंडिकोपाध्यायः इति शब्दः वर्तते। एतस्य किं तात्पर्यम्? अत्र खंडिकोपाध्याय इति शब्दे यः खंडिक इति शब्दः तस्य अर्थद्वयं कोशग्रन्थेषु उपलभ्यते। खंडिकः इति शब्दस्य एकः अर्थः भवति क्रुद्धः, क्रुद्धोपाध्यायः, एवं तस्य अर्थः भवति। यतोहि यदा तत्र वैदिकः यः सम्यक्तया वेदाभ्यासं कृतवान् भवति तस्य कर्णयोः अशुद्धम् उच्चारणं शूलवत् प्रतीयते। समाध्येतोः तत् अशुद्धं श्रुत्वा सः शीघ्रं क्रुध्यति। अतएव सः शिष्याय क्रुद्धः सन् चपेटां ददाति एवं रूपेण तत्र प्रयोगः तस्य भवति इति एकः पक्षः। अपरः पक्षः वर्तते तत्र खंडिक इति कश्चन ऋषिपुत्रः वर्तते, तस्य खंडिकः इत्येव नाम। यतोहि सः अध्यापनं कर्म करोति तदेव सः खंडिकोपाध्यायः। तस्य ऋषेः नाम साम्प्रतं न स्मरामि। एतस्मिन् विषये तत्र दत्तं वर्तते वाचस्पत्यम् इति कोशे। तत्र तादृशः विचारः कश्चन तत्र लघुरूपेणैव आगतः। तत्र खंडिकानामधेयः ऋषिपुत्रः यः वेदाध्ययनं करोति तस्मिन् समये कश्चन शिष्यश्चेत् तत्र उदात्तस्थाने अनुदात्तं करोति तस्मै च पेटां ददाति इति द्वितीयः पक्षः। तृतीयः पक्षः अपि कश्चन वर्तते। तत्र खंडिक इति संज्ञा भवति अथर्वाणां। तथा अथर्ववेदस्य अध्येतारः ये सन्ति तेषां केषाञ्चित् तत्र खंडिकः इति संज्ञा भवति अथर्वाणां। अथर्व कस्यचित् भागस्य अथर्ववेदस्य खंडिकी नामधेयस्य यः तत्र अध्यापनं विदधाति सः खंडिकोपाध्यायः कथ्यते। एवं रूपेण खंडिकोपाध्यायस्य एवं बहुताः अर्थाः तत्र प्रसिद्धाः सन्ति। अयं प्रयोगः अतीव महत्त्वपूर्णः वर्तते। इमं प्रयोगम् आदायैव सम्प्रदानसंज्ञाविचारविषये तत्र भवति यत् अयं तत्र इयं या संज्ञा सम्प्रदानसंज्ञा
सा अन्वर्थः न भवति। यतोहि अन्वर्थः चेत् स्यात् तर्हि संप्रदानं नाम तत्र स्वत्वनिवृत्तिपूर्वक परसत्वोत्पादन रूपः अर्थः स्यात्। तेन शिष्याय चपेटां ददाति तस्मै चपेटां ददाति इति भाष्य प्रयोगः कथमपि न भवितुमर्हति। अनेन ज्ञायते यत् कर्मणा यम विपरीति स्वसंप्रदानं यत् कथनं वर्तते पाणिनेः तदेव उचितमस्ति। यत् कर्ता कर्म द्वारा यम संबद्धुम इच्छति तत्संप्रदानम्। अत्र कर्म वर्तते चपेटा इति। तेन कर्मणा सह शिष्यं संबद्धुम इच्छति। अतः शिष्यः संप्रदानं भवति। तेन तस्मै चपेटां ददाति प्रयोगः निष्पद्यते। अतएव रजकाय वस्त्रं ददाति इत्यपि प्रयोगः निष्पद्यते। रजकस्य वस्त्रं ददाति इति प्रयोगः साधु नास्ति। एतस्य भाष्य प्रयोगस्य सत्त्वात् इत्येवं कश्चन विचारः भवति। प्रकृतमनुसरामः। तत्र यदा भेदकाः उदात्तादयः यथा अत्र उदाहरणं दत्तं वर्तते तर्हि तपर्करणस्य प्रयोजनमस्ति न वा इति प्रश्नः। अस्ति प्रयोजनमेतत् किं तर्हि अर्थात् अस्ति तस्य प्रयोजनम् इति। अतएव तत्र तपर्करणं वर्तते येन तत्र उदात्तादि विशिष्टानामपि आकाराणां वृद्धिसंज्ञा भवति। अत्र अपरः पक्षापि आयाति। भेदकत्वात् गुणस्य इति वक्तव्यं। किं प्रयोजनम्? आनुनासिक्यं नाम गुणः तद्भिन्नस्यापि ग्रहणं स्यात्। गुणस्य भेदकत्वात् इति विषये इति वक्तव्यम् इति वार्तिकं वर्तते तस्यापि व्याख्यानं विदधाति। यतोहि पूर्वं भेदकत्वात् स्वरस्य इति तत्र कथितं वर्तते। तेन उदात्तादीनां ग्रहणं तु भवति किन्तु अनुनासिकत्वगुणविशिष्टस्य अननुनासिकत्वगुणविशिष्टस्य स्वरूपस्य ज्ञानं कथं स्यात्? यद्यपि अननुनासिकत्वगुणविशिष्टस्य स्वतः एव प्राप्तिः भवति उदात्तादीनां कथनात्, किन्तु अनुनासिकत्वगुणविशिष्टस्य कथं ग्रहणं स्यात्? एतदर्थम् अत्र भेदकत्वात् गुणस्य इति वार्तिकम् अत्र कथितं वार्तिककारेण। आनुनासिक्यं नाम गुणः तद्भिन्नस्य ग्रहणं यथा स्यात् एव एतदर्थम् अत्र तपर्करणं करणीयम्। किंच कारणं न स्यात्? भेदकत्वगुणस्य भेदकः गुणः अतः तस्य भिन्नत्वं स्यात्। तदर्थम् अत्र प्रयत्नः करणीयः। कथं पुनर्ज्ञायते भेदकः गुणः? अत्र गुणाः भेदकाः भवन्ति। अत्र किं प्रमाणं वर्तते? प्रायः पतंजलिः लौकिकं प्रयोगम् अथ च वैदिकं प्रयोगम्। लौकिक इत्युक्ते लोके विख्याताः ये व्यवहाराः। वैदिक इत्युक्ते वेद विषये वेद व्यवहार विषये तत्र यागादि विषये ये व्यवहाराः ये तत्र स्वरूपविशेषाः कथिताः सन्ति ते सर्वे तत्र उदाहरणत्वेन अत्र गृह्यन्ते इति कृत्वा अत्र एवं हि दृश्यते लोके एकोऽयमात्मा उदकं नाम तस्य गुणभेदात् अन्यत्वं भवति। अन्यदिदं शीतम् अन्यदिदम् उष्णमिति। भगवान् भाष्यकारः यं पदार्थं व्याख्यातुं गृह्णाति तस्य ये ये पक्षाः भवन्ति ते सर्वे पक्षाः तैः उत्थाप्यन्ते। तेषां तत्र सम्यक् विचारोऽपि भवति। यद्यपि कात्यायनोऽपि तथैव
तं प्रश्नम् उत्थापयति विचाराय, किन्तु कदाचित् तत्र व्यवस्था तत्र भिन्ना जायते। यतो हि अत्र भेदकत्वात् स्वरस्य यत् युक्तं वर्तते तत्र भेदकत्वात् गुणस्य इति वक्तव्यम् इत्येव तत्र स्यात्। गुणत्वेन उदात्तादीनामपि ग्रहणं स्यात्, अनुनासिकत्वस्यापि ग्रहणं स्यात्। तत्र भेदकत्वात् स्वरस्य भेदकत्वात् गुणस्य इति तत्र वार्तिकद्वयं न करणीयं, यतो हि गुणत्वेन उदात्तादयः गुणाः एव भवन्ति, यथा नासिक्यं गुणः भवति इति कृत्वा भेदकत्वात् गुणस्य इत्यनेनैव सर्वं स्यात्। किन्तु तथा न कृतम्। अत्र कारणं किमस्ति? अयं प्रश्नः तु भवितुमर्हति। गुणत्वेन उदात्तादयः गुणः इत्यपि अन्यत्र कथितं वर्तते, गुणत्वेन एतेषां ग्रहणं स्यात्। तदा उच्यते यत् न हि कश्चित् स्वरवर्णः उदात्तादीन् विहाय उच्चारयितुं शक्यते। सर्वेपि स्वराः अज्वर्णाः उदात्तत्वेन अनुदात्तत्वेन स्वरितत्वेन वा उच्चार्यन्ते, किन्तु अनुनासिक के विषये इत्थं नास्ति। ये नित्याः अनुनासिकाः वर्णाः त एव सर्वदैव अनुनासिक्यमेव उच्चार्यन्ते। तेषु अजवर्णाः एव भूता न सन्ति। अजवर्णाः अनुनासिकाः अपि भवन्ति, अननुनासिकाः अपि भवन्ति। प्रयोग विशेषान् विहाय सर्वत्र अननुनासिका एव अचः उच्चार्यन्ते इति कृत्वा तत्र आनुनासिक्यं यद्वर्तते या अनुनासिकत्वं यद्वर्तते तत् गुणेष्वपि तस्य किञ्चित् विशिष्टं स्वरूपं वर्तते। अत्र कश्चन सूक्ष्मः भेदः इति ज्ञात्वैव वार्तिककारेण भेदकत्वात् स्वरस्य इति पूर्वम् उक्तवान्। तस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। अनन्तरं भेदकत्वात् गुणस्य इति गुणपदेन केवलम् अनुनासिकस्यैव ग्रहणमत्र विहितं वर्तते। अतएव तादृशः प्रयोगः तद्रूपेण उदाहरणमत्र दत्तं वर्तते। अत्र लिखितं वर्तते एकोम अयम आत्मा उदकम नाम। तो एको अयम आत्मा उदकम नाम इत्यस्य किं तात्पर्यम्? अत्र आत्मा इति शब्दस्य व्यवहारः वर्तते। एतस्य किं तात्पर्यमस्ति? वस्तुतः अत्र एकोऽयम् आत्मा उदकं नाम इत्यस्य विषये तत्र उदकत्वजाति योगात् अत्र एकत्वं न विवक्षितम्। अर्थात् अत्र एको अयम् आत्मा उदकत्वजाति विशिष्टः उदकत्वजाति रूपः अयम् आत्मा एवं रूपेण तत्र जातिपक्षमादायैव अत्र आत्मा शब्दस्य प्रयोगः वर्तते। अतः एकत्वं न विवक्षितं वर्तते। तर्हि अत्र विशिष्ट भाजनस्थम एकम उदक द्रव्यम एवं रूपेण अत्र एतस्वरूपं वर्तते। विशिष्ट भाजनस्थम एकम उदक द्रव्यम एकोऽयमात्म उदकं नाम एतस्य तात्पर्यम्। तस्य गुणभेदात् अन्यत्वं भवति, यथात् भेदः भवति। यदेवि जलस्य रूपम् एकमेव सर्वत्र, तत्र नद्यां भवतु, सरोवरे वा भवतु, कूपे भवतु,
तत्र भिन्ने भिन्ने जलपात्रे भवतु एकमेव उदकं तत्र, किन्तु विशिष्टभाजनस्थम् उदकम् अन्यत् एतद् विशिष्टभाजनं युक्तम् उदकम् अन्यत् तद् विशिष्टभाजन युक्तम् उदकद्रव्यम् अन्यत् एवं विशिष्टभाजनोपाधिभेदात् उदकेषु भिन्नता जायते इति मत्वा एतत् कथनं वर्तते। तेन अन्यद् विशिष्टभाजन युक्तम् उदकं शीतम् अन्यद् विशिष्टभाजनं युक्तं जलम् उष्णम् एवं रूपेण तत्र गुणभेदात् तत्र भेदः दृश्यते लोके। अतः गुणः भेदकः इति सिद्धं भवति। यदा लोकव्यवहारेण कस्यचित् निर्णयः क्रियते तर्हि तद्विपरीताः अपि व्यवहारः दृश्यन्ते लोके। इत्थं दृश्यते। ननु च भोः वे अभेदका गुणा अपि दृश्यन्ते तद् यथा देवदत्तो मुण्ड्यपि जट्यपि शिख्यपि स्वाम आख्यां न जहाति तथा बालो युवा वृद्धः वत्सो दम्यः बलिवर्धः। गुणः अभेदका इत्यपि दृश्यते। यथा देवदत्तः स एकः एव दत्तः, स कदाचित् मुण्डी भवति, कदाचित् जटी भवति, कदाचित् शिखी भवति। तो एतासु सर्वासु अवस्थासु देवदत्त इति स्वीयाम् आख्यां न जहाति। सः सर्वत्र जटी अपि मुण्डी अपि शिखी अपि सः व्यक्तिविशेषः देवदत्त इत्येव उच्यते। तेन ज्ञायते तत् तेषां मुण्डित्व जटित्व शिखित्व आदि धर्माः ये सन्ति तेषु धर्मेषु गुणरूपेषु सत्स्वपि तत्र देवदत्त तत्त्वम् एकमेव सर्वत्र वर्तते। अतः एते गुणाः तत्र भेदकाः न भवन्ति। एवं न भवति मुण्डी देवदत्तः भिन्नः, जटी देवदत्तः भिन्नः, शिखी देवदत्तः भिन्नः इति। सामान्यतः सर्वत्र देवदत्तस्यैव प्रतीतिर्बजायते। एवं बलिवर्धः वर्तते। स कदाचित् बालः भवति, कदाचित् युवा भवति, कदाचित् वृद्धा भवति, कदाचित् वस्या भवति, कदाचित् तस्य दमनं क्रियते, शिक्षणं क्रियते। तो सर्वासु अवस्थासु सः बलिवर्धः एव कथ्यते। एते बालादयः ये धर्माः तेषु धर्मेषु सत्स्वपि तत्र बलिवर्धत्वं तस्य न हीयते कुत्रापि, न च भिद्यते। एवं रूपेण एतस्य सत्त्वात् गुणः अभेदकः इति वक्तुं शक्यते। यदा अभेदकः तर्हि अत्र तपर्करणस्य आवश्यकता नास्ति या अस्ति वा किमत्र विचारः करणीयः। अत्र उच्यते उभयम् इदं गुणेषु उक्तम् भेदकः अभेदकः किं पुनरत्र न्याय्यम्। अर्थात् अत्र भेदकः गुणः इत्यपि पक्षः लोके प्रसिद्धः वर्तते, अभेदकः गुणः इत्यपि पक्षः लोके प्रसिद्धः वर्तते। तो उभयोः पक्षयोः सतोः कतरः पक्षः न्याय्यः इति विचारते। अतएव किं पुनरत्र न्याय्यम् एवं रूपेण तत्र प्रश्नः वर्तते। चरे अभेदकाः गुणाः इत्येव न्याय्यम् अयमेव पक्षः ध्यायान् वर्तते। यद् गुणाः अभेदकः इत्येव कुत एतत् यदयम् अस्ति तदि सत्यक्षणामनमुदात्तः इति उदात्तग्रहणं करोति। यदि भेदकः गुणः स्युः उदात्तमेव उच्चार्यते। एवं अनेकानि सूत्राणि सन्ति यत् स्वरविशेषस्य विधानं विदधति। अत्र इदं सूत्रम् अस्ति ददि सत्यक्षणाम्
उद्देश्य विहितः यः अनङ्गादेशः सः उदात्तः भवति। चेत् गुणः अभेदकाः तर्हि अनङ्ग इति उदात्तमेव उच्चरितः स्यात्। कथम उदात्तस्य विधानं क्रियते? अत्रोच्यते यत् गुणाः भेदकाः सन्ति अभेदकाः सन्ति, अतः कदाचित् उदात्तस्य कदाचित् अनुदात्तस्य कदाचित् स्वरितस्यापि उपस्थितिर्न भवेत् इति कृत्वा तत्र उदात्तोच्चारणं विहितं वर्तते। यतोहि यदा उदात्त निपातनं करिष्यते इति स्यात् तर्हि यदा सः स्यात् अनङ् तत्तेन स्वरेण तत्स्वरूपं स्यात्। अत्र एतस्मिन् विषये तत्र पक्षद्वयमपि टीकाकारैः उपस्थापितं। यत् कः पक्षः अत्र वर्तते? एतानि पाणिनिसूत्राणि तत्र तैश्वर्येण पठितानि सन्ति अथवा एकश्रुत्या पठितानि सन्ति इति पक्षः कैयटेनापि उपस्थापितः, नागेशभट्टेनापि उपस्थापितः। कश्च पक्षात्र करणीयः चेत् एकश्रुतिपाठः, तर्हि क्वचित् स्वर विशेषस्य परिज्ञापनाय सूत्रकारः तत्र एकत्र तत्र उदात्तादिकं विदधाति पाठविषये। अतएव तत्र एकश्रुतिपाठ इति स्वीक्रियते। एकश्रुत्या पाठः वर्तते। तत्र कैयटः कथयति एकश्रुत्या सूत्राणि पठ्यन्ते इति क्वचित् उदात्तोच्चारणं तद्विवक्षार्थम्। अत्र केवलं तत्र उदात्तः एव स्वीक्रियते, अनुदात्तः एव स्वरितः वा स्वीक्रियते, अन्य सर्वं तत्र एकश्रुत्या तत्र पाठः वर्तते। एवं रूपेण विचारं कृतवान् वर्तते। एवमेव तत्र नागेशभट्टः अपि तत्र कथयति यद्यपि अध्येतारः एकश्रुत्यैव अङ्गानि पठन्ति ब्राह्मणवत् तथापि व्याख्यानतो नासिकत्वादिवत् उदात्तादि निपातनादि ज्ञानमित्याहुः एवं रूपेण भवति। सः तत्र सम्यक् वदति सम्पूर्णाष्टाध्यायी आचरणे श्रुत्या पठित इत्यत्र न मानं, क्वचित् कस्यचित् पदस्य एकश्रुत्या पाठः एवं रूपेण स्वीकरोतु। अत्र सः मन्यते अत्र एकश्रुतिपाठः सर्वत्र नास्ति, यत्र कुत्रापि तत्र वर्तते। एवं रूपेण तत्र विचारः नागेशभट्टेन कृतः। सः कथयति एकश्रुतिश्च विभाषा छन्दसीति वैकल्पिकी, तत्पाठे क्वचित् उदात्तोच्चारणं विवक्षार्थं तैश्वर्येण पाठम् अभिप्रेत्य तु प्रकृतसूत्रस्थं ज्ञापकम् इति अविरोधः। अन्ये तु इति अरुचिबीजं तु निपातनं सामान्य दृष्टे प्रयोगे प्राप्ते अन्यादृश प्रयोगकरणं तद्रूपाश्च ज्ञातात् हि तत्रोदात्तादि विवक्षा तिष्ठति इत्यत्रापि द्वन्द्व प्रयुक्तान्तोदात्ते उच्चारणीये आद्युतोच्चारण विवक्षार्थम्। एवं रूपेण तत्र सः प्रतिपादयति कि सम्पूर्णाष्टाध्यायी भाष्य तत्र आचरणे श्रुत्या पठिता अत्र मानं नास्ति। अर्थात् एतेषां मते यत्र कुत्रापि तत्र एकश्रुतिपाठः भवतु नाम, किन्तु सम्पूर्णाष्टाध्यायी एकश्रुत्या न पठिता इति वर्तते। अत्र कश्चन विचारः अत्र करणीयः। कः पक्षाध्यायः? अष्टाध्यायी त्रैश्वर्येण पठिता वर्तते, एकश्रुत्या वा पठिता वर्तते।
तत्र एतेषां विषये केवलं नागेशभट्टं भट्टोजीदीक्षितं च विहाय सर्वेपि एकश्रुतपाठमेव अङ्गीकुर्वन्ति। यथा रत्नप्रकाशकारः स्वटीकायाम् एकश्रुत्यापाठश्रवानुभवसिद्धत्वे प्रत्यक्षानुज्ञापकेन एकश्रुतिपाठं साधयति, एवं रूपेण एकश्रुतिपाठं समर्थयति। उद्योतनकारः, विवरणकारः, नारायणीकारः एते सर्वेपि एकश्रुतिपाठमेव अङ्गीकुर्वन्ति। भट्टोजीदीक्षितः तत्र शब्दकौस्तुभे त्रैश्वर्यपाठं स्वीकरोति। ये आधुनिकाः सन्ति विचारकाः यथा युधिष्ठिरमीमांसकः एते सर्वेपि एकश्रुतिपाठमेव स्वीकुर्वन्ति। तत्र किं ज्यायान् वर्तते? पक्षः ज्यायान् एकश्रुतिपाठः अथवा तत्र त्रैश्वर्यपाठः। तत्र विचारेण ज्ञायते एतस्मिन् विषये परंपरा एव प्रमाणं भवति। तो यथा वेदाध्ययनस्य परंपरा वर्तते एवमेव वेदांगाध्ययनस्य परंपरा वर्तते वैदिकेषु। तत्र कीदृशी अध्ययन परंपरा वर्तते? यथा वेदानां तत्र वेदमन्त्रान् गुरुः पूर्वं सस्वरम् उच्चारयति, तथैव शिष्यान् शिक्षयति। एवमेव अष्टाध्यायी ग्रन्थोऽपि पाठ्यते। तत्रत्यानि यानि सूत्राणि सन्ति तत्र पूर्वम् एकं सूत्रम् आचार्यः उच्चारयति, शिष्यस्य तथैवोच्चारयति। तत्र त्रैश्वर्येण अध्ययन परंपरा न वर्तते। एवमेव कल्पस्य, शिक्षाशास्त्रस्य, ज्योतिषशास्त्रस्य, छन्दशास्त्रस्य एतेषां समेषामपि वेदांगानां यत् शिक्षणं भवति तत् एकश्रुत्यैव शिक्षणं भवति। त्रैश्वर्यविषये तत्र विचारः न वर्तते। एवं भूतायाः परंपरायाः सत्त्वात् एकश्रुत्या पाठः यः पक्षः वर्तते कैयटस्य परंपरादृष्ट्या स एव पाठः अत्र तत्र अङ्गीकरणीयः। तेन एकश्रुत्या एव अष्टाध्यायी पठिता वर्तते। यत्र कुत्रापि स्वरविशेषस्य उच्चारणं भवति तत् तादृशस्वरविशिष्टः शब्दः वर्णो वा उच्चार्यते इत्येव वक्तुं शक्यते। तो एवं विचारः कश्चन अत्र भवति। अत्र पुनः अपि विचारः भवति, यदि तर्हि अभेदकाः गुणाः अनुदात्तादेः अन्तोदात्ताच्च यद उच्यते तत्स्वरितादेः स्वरितान्ताच्च प्राप्नोति। यदा अभेदकाः गुणाः सन्ति एवं कश्चन वर्णः कश्चन शब्दः वर्तते यः अनुदात्तादि भवति। अनुदात्तादेः अन्तोदात्ताच्च यदुच्यते तत्स्वरितादेः स्वरितान्ताच्च भी प्राप्नोति। अनुदात्तादि यह शब्द तस्मात् एतस्य विधानं भवति। अनुदात्तान्त उदात्तान्तः यह शब्द तस्मात् एतस्य विधानं भवति। एवं स्वरितादेः तद्विधानं स्वरितादेः अपि स्यात् स्वरितान्ताच्च अपि स्यात् इति प्रश्नः। अत्र एतद् यत् कथनं वर्तते तत् उपलक्षणं भवति। उदात्तादेः विहितः अनुदात्तान्ताच्च विहितः तद उदात्तादेः अनुदात्तादेः स्यात् अनुदात्तान्तः स्यात् एवं रूपेण तत्र कल्पना अपि करणीया वर्तते। तो सर्वत्र एवं भूतः कश्चन प्रसङ्गः आगच्छेत् गुणः अभेदकः इति पक्षे नैष दोषः। भाष्यकारः प्रतिपादयति अयं दोषः न भवति। कथम्? आश्रीयमाणः गुणः भेदकः भवति। सामान्येन यदा कस्यचित् उच्चारणं भवति तत् गुणः अभेदकः इति पक्षे सर्वेषाम् उदात्तादीनाम् अनुनासिकादीनां तत्र ग्रहणं भवति। किन्तु कश्चन यदा गुणविशिष्टः उच्चार्यते, गुणविशेषः तत्र विशेषणत्वेन उक्तः वर्तते। यथा उदात्तः आकारः, अनुदात्तः आकारः, स्वरितः आकारः एवं रूपेण तत्र कथितं वर्तते। तत्र तादृशगुणविशिष्टः एव गृह्यते।
तस्मिन् पक्षे गुणाः भेदकाः भवन्ति। अतएव उच्यते आश्रीयमाणः गुणः भेदकः भवति। अनाश्रीयमाणः गुणः अभेदकः, किन्तु आश्रीयमाणः गुणः भेदकः भवति। लोके तथा व्यवहारोऽपि दृश्यते। शुक्लम् आलभेत कृष्णम् आलभेत, तत्र शुक्लस्यैव ग्रहणं भवति, रक्तस्य पीतस्य कृष्णस्य ग्रहणं भवति। कृष्णम् आलभेत इत्युक्ते कृष्णस्य पदार्थस्य ग्रहणं भवति, रक्तस्य पीतस्य हरितस्य वा ग्रहणं भवति। तत्र यः शुक्लम् आलब्धव्य कृष्णम् लभते नहि तेन यथोक्तं कृतं भवति। यः शुक्लं वस्त्रादिकं तत्र वाञ्छति तत्र कृष्णम् आलभते चेत् तर्हि तेन कार्यं तस्य न भवति, यतोहि तत्र व्यवहारेऽपि दृश्यते। एतस्मिन् विषये रक्तवस्त्रम् एव धारयेत्, कस्मिन् कार्यविशेषे तत्र कृष्णवस्त्रं धारयेत्, कस्मिन् कार्यविशेषे तत्र पीतवस्त्रं धारयेत्। एवं कार्यविशेषे यस्य यस्य तत्र गुणविशिष्टस्य ग्रहणं भवति तस्यैव तत्र तेनैव तत्र कार्यं क्रियते, भिन्नेन कार्यं न क्रियते इत्यर्थः। तो अत्र किं करणीयम्? अत्र अयं तकारः किमर्थः वर्तते एतस्य विषये गुणाः तत्र अभेदकाः सन्ति, भेदकाः वा सन्ति। सामान्यरूपेण गुणाः अभेदकाः, किन्तु एते गुणानां तत्र विशेषेण व्यवहारः भवति, तत्र गुणाः भेदकाः भवन्ति इति एवं पक्षः भवति। तेन अत्र दीर्घात् तत्र यः आकारः तेन आकारेण उदात्त विशिष्ट आकारस्य, अनुदात्त विशिष्ट आकारस्य, स्वरित विशिष्ट आकारस्य, आनुनासिक्यस्य आकारस्य ग्रहणं स्यात्। एतदर्थं तत्र तपर्करणम् आवश्यकं वर्तते इत्ययं सिद्धान्तः अत्र सम्यक्तया प्रतिपादितः। अधुना तत्र कस्यचित् एकदेशिनः या कस्यचित् शिष्यस्य तत्र भिन्नरूपेण प्रश्नः विहितः। असन्देहस्तर्हि तकारः ऐच् इत्युच्य माने संदेहः स्यात्, किम् इमौ ऐचौ एव आहुषित आकारोऽपि यत्र निर्दिश्यते। तो ऐच् इति वृद्धिरादैच् इति ऐच् इति केवलं यदा उच्यते तर्हि संदेहः स्यात्। अत्र केवलम् ऐकारस्य उकारस्य विग्रहणं भवति, आहुषित आकारस्यापि ग्रहणं भवति। एतस्य विषये उच्यते संदेह मात्रम एतद् भवति, अर्थात यत्र यत्र संदेहः तत्र तत्र सर्वत्र संदेहस्य निवृत्तये तत्र यत्न विशेषः पूर्वमेव अस्माभिः स्वीकृतः वर्तते। सर्वसंदेहेषु चेदम् उपतिष्ठते व्याख्यानतो विशेषपत्रिणे संदेहादलक्षणम्। अत्र यह प्रश्नः अनेन उपस्थापितः ऐच् केवलम्, अर्थात यदा तपर्करणं न क्रियते तो ऐच् एवं स्यात्, वृद्धौ सत्याम् ऐच् एव केवलमेव स्यात्। तो वृद्धिरैच् एवं सूत्रस्य स्वरूपं स्यात्। तदा अयं सन्देहः भवितुमर्हेत् यत् केवलम् ऐकारस्य औकारस्य वृद्धि संज्ञा भवेत्, आकारस्य वृद्धि संज्ञा न स्यात्। एतदर्थं तपर्करणं वर्तते इति कस्यचित् कथनमस्ति। तत्र उच्यते एवं भूतस्थले तत्र संदेहस्य आवश्यकता न भवति। किमर्थं? सर्वसंदेहेषु चेद उपतिष्ठते व्याख्यानतो विशेषपत्रिणे संदेहादलक्षणम्। अत्र व्याख्यानं भविष्यति यत्र आ ऐ औ एवं रूपेण अत्र एते त्रयः अत्र उपस्थिताः भवन्ति। आ ऐ इत्यत्र छेदः भवति, विभागः वर्तते। तो ऐच् एव ऐच् इति प्रत्याहारः, तेन ऐकारस्य उकारस्य ग्रहणं भवति। एवं रूपेण त्रयाणां ग्रहणम् इति व्याख्यास्यामः। आकारस्य, ऐकारस्य, उकारस्य, तेषां त्रयाणां ग्रहणं भवति। अन्यत्रापि हि अयम् एवं जातीयकेषु संदेहेषु न कञ्चित् यत्नं करोति। अन्यत्रापि
यहाँ एवं भूताः संदेहः यत्र भवन्ति संदेहेषु किमपि यत्न विशेषं न करोति तद् यथा औतों शशोः अत्रापि कश्चन प्रयत्न विशेषः नैव क्रियते व्याख्यानेनैव तत्र क्रियते तत्र औत ओम एवं रूपेण तत्र व्याख्यानं जायते तो व्याख्यानेनैव सर्वत्र संदेहस्य निवृत्तिः करणीया इति भगवान् भाष्यकारः अत्र वदति पुनः अत्र विचारः भवति इदं तर्हि प्रयोजनं तपर्करणस्य इदं प्रयोजनं वर्तते आन्तर्यतः त्रिमात्र चतुर्मात्राणां स्थानिनां त्रिमात्र चतुर्मात्राः आदेशाः मा भूवन् इति एतदर्थं तपर्करणं वर्तते अर्थात् तत्र तपर्करणं न स्यात् तर्हि क्वचित् आकारः ऐकारः उकारः यः वर्तते तो आन्तर्यतः क्वचित् त्रिमात्रिकस्य विधानं स्यात् चतुर्मात्रिकस्य वा विधानं स्यात् यतोहि स्थानेन्तरतमः प्रसंगे सदृशतम आदेशः स्यात् इति नियमस्य सत्त्वा सादृश्य तथा प्रमाणकृत सादृश्यमादाय त्रिमात्राणां चतुर्मात्राणां तत्र विधानं भविष्यति यतोहि आन्तर्यं तत्र चतुर्भिः तत्र चतुर्भिः प्रकारैः गृह्यते स्थानकृत गुणकृत अर्थकृत प्रमाणकृत अत्र स्थानकृत प्रमाणकृत रूपेण तो प्रमाणतः आन्तर्यमादाय त्रिमात्रिकाः चतुर्मात्रिकाः तत्र भवेयुः तेन भवन्तु इति एतदर्थं तपर्करणं वर्तते एवं भूतानि उदाहरणे कीदृशानि सन्ति यथा खट्वा इन्द्रः खट्वेन्द्रः खट्वा उदकं खट्वोदकं खट्वा ईश्वा खट्वेश खट्वा ऊढ खट्वोढ इति गुणस्य उदाहरणं खट्वा इन्द्र अत्र तत्र खट्वा आकारः द्विमात्रिकः इकारः एकमात्रिकः अनयोः मध्ये तत्र गुणः खट्वेन्द्रः इत्यत्र त्रिमात्रिकः गुणः स्यात् तत्र खट्वा उदकम् इत्यत्रापि तथैव त्रिमात्रिकः तत्र ओकारः स्यात् एवं खट्वा ईशा खट्वेशा इत्यत्र खट्वा इत्यत्र आकारः द्विमात्रिका ईशा इत्यत्र ईकारः द्विमात्रिकः आन्तर्यात् चतुर्मात्रिकः गुणः स्यात् एकारः खट्वा ईढ ऊढ इत्यत्रापि गुणः चतुर्मात्रिकः स्यात् एवं वृद्धि विषयेपि खट्वा एलक खट्वा इति आकारः द्विमात्रिकः एलकः इति एकारः द्विमात्रिकः तो एवं वृद्धि विषये सर्वत्रैव चतुर्मात्रिकाः एव आकारस्य ऐकारस्य औकारस्य विधानं स्यात् तेन खट्वा एलका खट्वैलका खट्वा ओदनः खट्वौदनः खट्वा ऐतिकायनः खट्वैतिकायनः खट्वा औपगवः खट्वौपगवः एवं भूतानि एतानि उदाहरणानि सन्ति तत्र एवं भूतः कश्चन दोषः स्यात् स दोषः न भवेत् एतदर्थम् अत्र तपर्करणं क्रियते पुनः अत्र विचारः भवति भवतु नाम तपर्करणं भवता क्रियते अथ क्रियमाणेऽपि तकारे कस्मादेव त्रिमात्र चतुर्मात्राणां स्थानां त्रिमात्र चतुर्मात्राः आदेशाः न भवन्ति तत्र तपर्करणेऽपि एतेषाम् आपत्तिः तु स्यादेव तत्रापि तदेव समाधानं तत्र तपर्करणेन तपरस्तत्कालस्य तत्कालस्य इति तकारस्य सत्त्वात् तेन आकारस्य द्विमात्रिकस्य ऐकारस्य उकारस्य द्विमात्रिकस्यैव तत्र वृद्धि संज्ञा भवति तत्र त्रिमात्रिकस्य चतुर्मात्रिकस्य आकारस्य ऐकारस्य उकारस्य वा वृद्धि संज्ञा न भविष्यति तदा उच्यते अत्र तपर्करणं यः वर्तते तत्र भवान् कथयति तः परो यस्मात् असौ तपरः तेन तु आकारस्य द्विमात्रिकस्य ग्रहणं स्यात् किन्तु ऐकारस्य उकारस्य कथं ग्रहणं स्यात् तदा उच्यते एवं नास्ति अत्र तपर इति शब्दस्य शब्दे तत्र समासद्वयं तः परो यस्मात् असौ तपरः तात परः तपरः अर्थात् अत्र बहुव्रीहि समासो वर्तते पंचमी तत्पुरुष समासोऽपि वर्तते
तो तात्परः तपरः इति यः पक्षः तं पक्षमादाय तत्र द्विमात्रिकस्य ऐकारस्य द्विमात्रिकस्य औकारस्य ग्रहणं भवति, अन्यस्य ग्रहणेन भवति। ततः परो यस्मात् इति विग्रहेण तत्र द्विमात्रिकस्य आकारस्य ग्रहणं भवति, तेन कुत्रापि कश्चन दोषः न प्रवर्तते। सर्वत्र द्विमात्रिकस्यैव आकारस्य ऐकारस्य औकारस्य वृद्धिसंज्ञा भवति इति ज्ञायते। अत्र पुनः तत्र अनुपत्तिं दर्शयति। यदि तादपि परः तपरः रिदो रप् तत्र यहैव स्यात् यवस्तवः लवः पवः अत् इत्यत्र न स्यात्। यदा तपर्करणं क्रियते रिदो रप् इत्यत्र यः दकारः तत् रित् इति वर्तते। रित् एवं अत्र रित् रिदोः इति वाक्यं वर्तते। रिदोः अप् अर्थात् ऋकारान्तः उकारः अन्तः यः धातुः तस्मात् अप् प्रत्ययः भवति। अत्र तकारस्य सत्त्वात् तत् ह्रस्वस्यैव ऋकारस्य ग्रहणं स्यात्, ह्रस्वस्यैव उकारस्य ग्रहणं स्यात्। एवं ह्रस्व ऋकारान्तः ह्रस्व उकारान्तः यः धातु तस्मात् अप्रत्ययः भवति इत्यर्थः स्यात्। तेन यः धातुः दीर्घ रीकारान्तः दीर्घ ऊकारान्तः तस्य ग्रहणं न स्यात्। यदा अत्र यवः यु मिश्रणे तत्र यु मिश्रणे स्तूयस्तवे अत्र तु ह्रस्वः उकारः अत्र तु स्यात् अप्रत्ययः, किन्तु लूय छेदने पूय पवने अत्र दीर्घ उकारः अत्र अप्रत्ययस्य विधानं न स्यात्। तेन लवः पवः इति सिद्धिः न स्यात्। अतः अत्र तपर्करणे कश्चन दोषः आयाति। प्रश्नः भवति, भगवान् भाष्यकारः एतत् समाधानं ददाति। अत्र नैष तकारः कस्तर्हि दकारः, अत्र तकारः नास्ति अपि दकारः वर्तते। दकारस्य सत्त्वात् तत्परस्तत्काले सूत्रस्य प्रवृत्त्यभावात् अतः ऋकारेण उकारेण च समेषामपि ह्रस्वदीर्घादीनां ग्रहणं स्यात्। तेन ह्रस्वऋकारान्तस्य दीर्घऋकारान्तस्य ह्रस्वऋकारान्तात् दीर्घऋकारान्तात् ह्रस्व उकारान्तात् दीर्घ उकारान्तात् धातोः अत्र अप्रत्ययः भविष्यति। तेन लवः पवः इत्यस्य सिद्धिः स्यात्। तत्र उच्यते चेत् सः तकारः नास्ति दकारः वर्तते, तर्हि दकारः किमर्थः तत्र योजितः वर्तते चेदुच्यते तत्र सन्देहनिवृत्त्यर्थं। तर्हि सन्देहस्य निवृत्तिः तु व्याख्यानतो विशेषप्रकरणे सन्देहादलक्षणम् इत्यनेनैव स्यात्। तर्हि किमर्थमत्र दकारः, दकारे किं प्रयोजनम् इत्यर्थः एवं प्रश्नः भवति। तत्रोच्यते अत्र किं दकारे प्रयोजनं, तदा उच्यते अथ किं तकारे प्रयोजनं। तत्र सामान्यरूपेण प्रश्नः भवति। यथा दकारे प्रयोजनं नास्ति तर्हि तकारे प्रयोजनमस्ति। तर्हि यदि असन्देहार्थः तकारः दकारोऽपि अथ मुक्सुखार्थः तकारः दकारोऽपि। मुक्सुखार्थ इत्युक्ते सम्यक्तया उच्चारणं विधानाय पृथक् पृथक् उच्चारणे तस्य वर्णस्य पृथक् पृथक् प्रतीतिः स्यात्। एतदर्थम् उच्चारणार्थं तस्य उक्तं वर्तते। यद्यपि एतत् समाधानं यत् उक्तं वर्तते सर्वस्य अनन्तरम् उक्तं वर्तते, तर्हि किं वस्तुतः तकारस्य केवलं मुखार्थं प्रयोजनं दकारवत् वर्तते वा इति सामान्यानां कश्चन तत्र प्रश्नः भवितुमर्हति। तत्र एवम् उच्यते यत् ऋद इति तत्र दकारः भवति, तस्य कथनं तु केवलं वस्तुतः सामान्येनैव
ऋकारस्य उकारस्य पृथक्तया ज्ञानं स्यात्, अन्यथा तत्र दकारस्य भावात् यणि सति रोः रोरप् इति सूत्रं स्यात्। तत्र यद्य व्याख्यानेन तस्य प्रतिपत्तिः तु भवितुमर्हे एव नास्ति, तथापि सरलया रीत्या तयोः ग्रहणं स्यात् इति कृत्वा तत्र दकारः विहितः स्पष्टतया वर्णपरिज्ञानाय इति वक्तुं शक्यते। अत्र तु तकारं विना तेषां सवर्णानां द्विमात्रिकानां तथा ग्रहणं न भवितुमर्हति इत्यत्र तत्र तकारः तेषां सवर्णानां ग्रहणाय वर्तते इति तत्र समाहितं वर्तते। अत एव अत्र यत् कथनं वर्तते, अथ मुक्सुखार्थः तकारः दकारोऽपि अत्र मुक्सुखार्थः तकार इत्यस्य किं तात्पर्यम्? तात्पर्यम् अत्रापि तथैव वर्तते। तत्र तकारेण यद्यपि तपरसत्कालस्य इति सूत्रेण तेषां ग्रहणानां तत्र सत्त्वा तथा तेन रूपेण तथा ग्रहणं क्रियते, किन्तु तकारश्चेत् न स्यात् तर्हि व्याख्यानेन तथा भवितुमर्हति द्विमात्रिकस्य आकारस्य ऐकारस्य औकारस्य ग्रहणं भवति। तथापि तत्र स्पष्टप्रतिपत्तये तत्र तपरकरणं कृतं वर्तते, येन तत्र तपरस्थकालिकसूत्रेण तेषां तथा ज्ञानं स्यात्। अपि च यत्र व्याख्यानं विनैव अर्थस्य प्रतिपत्तिः तत्र भवति, तत्र तथा कर्तुं शक्यते। एवं रीत्या एतद् व्याख्यानं जायते। अतः भगवान् भाष्यकारः सम्यक्तया तत्स्वरूपम् अत्र प्रतिपादितवान्। तत्र एवं अत्र कैयटः अपि तत्र विचारं प्रददाति। अत्र एवं स्थिते चोदयन्ति यद् एदर्थः तकारः तेन आकारस्य सम्बन्धाभावात् कथम आत् इत्येतत् पदम् उच्यते। अर्थात तकार यह वर्तते यदा एदर्थः अर्थात तत्र ऐकारस्य औकारस्य द्विमात्रिकस्य प्रतीति सात् एवं रूपेण वर्तते, तर्हि आत् इति स्वरूपं न स्यात्। तात्पर्येण एदर्थं तकारस्य उच्यते। आनुषंगिकं तु आकारार्थं। वस्तुतः तत्र तपरकरणं यत् वर्तते तत् ऐकारस्य द्विमात्रिकस्य उकारस्य ग्रहणार्थं तत्र मुख्यं वर्तते। आकारस्य सम्बन्धः तु आनुषांगिकः एव रूपेण तत्र स्वीकरोति। ज्ञापकद्वारेण हि आकारश्लेषे विज्ञापने प्रतिपत्तिगौरवं भवति, सति तु तकारे अर्थात तत्र ज्ञापकद्वारेण तत्र तकारः न क्रियते चेत् वृद्धिरैच् इत्येव स्यात्। तत्र अत्र आकारस्य प्रश्लेषः एवं रूपेण तत्र परिकल्पना स्यात्। व्याख्यानतो विशेषप्रत्रेण संध्याचरणम् इति रीत्या तत्प्रतिपत्तिगौरवं ज्ञानकृतगौरवं स्यात्। तो न हि उच्चारणं कृतम् एव गौरवं भवति, तत्र प्रतिपत्तिरूपमपि गौरवं भवति रूपेण तत्र विज्ञाते प्रतिपत्तिगौरवं भवति। सतिति तकारे आकारस्वरूप प्रतिपत्ति स्पष्टा भवति। तकार सहितस्य आकारस्य असंदिग्धानुकार्य प्रतिपादनार्थत्वात् विभक्त्यौ सत्याम् आत् इत्येतत् पदं सिद्धं भवति। एवं रूपेण प्रतिपादितवान्। यथा अस्माभिः पूर्वमेव उक्तं, यद्यपि व्याख्यातो विशेषप्रकरणे संदेहादलक्षणम् इति तत्र परिभाषयैव तत्र समाधानं भवितुमर्हति। तत्र तपरकरणस्य वस्तुतः आवश्यकता न भवति सामान्यतया, किन्तु स्पष्टप्रतिपत्तये सम्यक्तया ज्ञानार्थं तत्र तपरकरणम् आवश्यकं भवति। अतएव मुखसुखार्थः तकार इत्यस्य उक्तिः वर्तते। एवं रूपेण अत्र विचारः कस्य सञ्जातः। वृद्धिरादैच् इति सूत्रस्य व्याख्यानमपि अद्य सम्पन्नम् इत्येव अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।